अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। दिल्ली मन्त्रिमण्डलस्य प्रथमम् उपवेशनं सम्पन्नम्। उपवेशने विधानसभा सत्रे कैग इति प्रतिवेदनस्य उपस्थापनार्थं निर्णयः। तावत् आयुष्मान भारत योजना अपि स्वीकृतं गता। महिला समृद्धि योजनामधिकृत्य अपि समाचरिता चर्चा। प्रधानमन्त्री नरेन्द्र मोदी अद्य स्योल इति कार्यक्रमस्य कुर्यात् उद्घाटनम्। प्रधानमन्त्री तावत् अद्यैव कुर्यात् 98तमस्य मराठी साहित्य सम्मेलनस्य अपि उद्घाटनम्। विदेशमन्त्री डॉक्टर एस जयशंकरः उक्तवान्, कठिन वैश्विक भूराजनीतिक स्थित्यां G20 समूह देशानां दृष्टिकोणानुगुणं सामञ्जस्य स्थापनम् आवश्यकम्। अनेकेषु वैश्विक प्रकरणेषु उपस्थापितवान् भारतस्य पक्षम्। भारतमूलस्य काश पटेलः संवृत्तः FBI इत्येतस्य अभिकरणस्य निदेशकः। संयुक्तराज्य अमेरिका सांसदा प्रदत्ता अनुमतिः। अपि च क्रीडावार्तायां चैंपियंस ट्रॉफी इति क्रिकेट प्रतियोगितायां भारतेन कृतः विजयेन शुभारम्भः। बांग्लादेशदलं 6 क्रीडकानां हानिपुरस्सरं पराजितम्। इदानीं वार्ताः विस्तरेण। दिल्ली प्रदेशे भाजपा इति प्रशासनस्य प्रथमा मन्त्रणा नवनिर्वाचितायाः मुख्यमन्त्रिपदासीनायाः रेखा गुप्ता इत्येतस्याः अध्यक्षतायां गतसायं सचिवालये सम्पन्ना। उपवेशने समेऽपि मन्त्रिणः सम्मिलिताः अभवन्। मन्त्रिमण्डलस्य उपवेशनानन्तरं मुख्यमन्त्रिपदासीना रेखा गुप्ता उक्तवती यत् प्रथमे मन्त्रिमण्डलीये उपवेशने दिल्ल्यां 5 लक्षरूप्यकाणां लाभेन समम् आयुष्मान भारत योजनायाः प्रवर्तनस्य अथ विधानसभायाः प्रथमे उपवेशने 14 कैग इत्येतस्य प्रतिवेदनस्य उपस्थापनपरः निर्णयः गृहीतं गतः। आयुष्मान योजना दिल्ली में जो टॉपअप के साथ 5 लाख का टॉपअप जो हम दिल्ली सरकार की ओर से देंगे और 5 लाख रुपए केंद्र सरकार की ओर से दिया जाएगा, उसे सर्वसम्मति से पारित किया है। दूसरा विषय, कैग की रिपोर्ट्स 14 रिपोर्ट्स पेंडिंग हैं जो कि पिछली सरकार ने टेबल नहीं की। पहला ही हाउस जो होगा उसमें उन रिपोर्ट्स को पेश किया जाएगा। आज की कैबिनेट में ये भी पास किया गया है। दिल्ली कैबिनेट की पहली ही बैठक में 2 महत्वपूर्ण निर्णय लिए गए, जिसमें एक आयुष्मान भारत योजना को जल्द ही दिल्ली के अंदर लागू किया जाएगा, जिसमें 5 लाख टॉपअप के साथ होगा, यानी कि 5 लाख जो हैं केंद्र सरकार की आयुष्मान भारत योजना के तहत मिलेंगे, जबकि 5 लाख रुपए दिल्ली सरकार के तहत खर्च किए जाएंगे। इसके अलावा कैग की रिपोर्ट को भी जल्द ही विधानसभा के पटल पर रखा जाएगा। कैमरामैन आलोक गुप्ता के साथ गिरीश निशाना, डीडी न्यूज, दिल्ली। तत्रैव दिल्ली प्रदेशे समाचरिते भाजपा इति प्रशासनस्य मन्त्रिमण्डलीये उपवेशने मन्त्रिणां विभागानाम् आवण्टनमपि समारब्धम्। मुख्यमन्त्रिपदासीना रेखा गुप्ता वित्त राजस्व सामान्य प्रशासन विभाग महिला बालविकास सूचना जनसम्पर्क सदृशान् अनेक प्रमुख विभागान् सम्भालयिष्यति। तत्रैव प्रवेश साहब सिंह वर्मा PWD विधायी प्रकरण जल गुरुद्वारा विभागान् प्राप्तवान्। तावत् आशीष सूदः गृह विद्युत नागर विकास शिक्षोच्च शिक्षा प्रशिक्षण प्रविधि विभागानाम् उत्तरदायित्वं सम्भालयिष्यति। तत्रैव मनजिन्दर सिंह सिरसा इत्यनेन उद्योग खाद्यापूर्ति वन पर्यावरण योजना विभागादयः अवलोकयिष्यते। रवीन्द्र सिंह इंद्राजः तावत् समाज कल्याण सन्निभान् विभागान् प्राप्तवान्। तत्रैव कपिलमिश्रः विधि न्याय श्रम वृत्त्यवसर विकास कला संस्कृति भाषा पर्यटन विभागानाम् उत्तरदायित्वं सम्भालयिष्यति। एतदतिरिच्य डॉक्टर पंकज कुमार सिंह इत्येतस्मै स्वास्थ्य परिवहन सूचना प्रविधि विभागाः प्रदत्तं गताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य दिल्ल्यां 98तमस्य अखिल भारतीय मराठी साहित्य सम्मेलनस्य उद्घाटनं कुर्यात्। अत्रावसरे असौ जनसमूहमपि सम्बोधयेत्।
अद्य आरभ्य 23 दिनाङ्कं यावत् आयोज्यमाने एतस्मिन् सम्मेलने समूहचर्चा, पुस्तकप्रदर्शनी, सांस्कृतिककार्यक्रमाः अथ प्रतिष्ठितसाहित्यकारैः समं संवादसत्रादीनि आयोजिताः भविष्यन्ति। ध्येयं यत् सद्य एव प्रशासनेन मराठी भाषा शास्त्रीयभाषात्वेन उद्घोषिता आसीत्। तावत् एतस्य सम्मेलनस्य उद्देश्यं मराठीसाहित्यस्य प्रासङ्गिकतायाः उत्सवस्य आयोजनम् अस्ति। एतस्मिन् मराठीसाहित्यसम्मेलने पुणेनगरात् दिल्लीं यावत् साहित्यिकरेलयात्राद्वारा 1200 प्रतिभागिनः सम्मिलिताः भविष्यन्ति। प्रायः भूयोपि 2600 कवितानां प्रस्तुतिः अथ 50 पुस्तकानां लोकार्पणं विधास्यते। एतस्मिन् सम्मेलने देशस्य प्रतिष्ठिताः विद्वांसः, लेखकाः, कवयः, साहित्यप्रेमिणः च सम्मिलिताः भविष्यन्ति। प्रधानमन्त्री नरेन्द्र मोदी अद्य सोल कॉन्क्लेव इति स्कूल ऑफ अल्टिमेट लीडरशिप इत्येतस्य कार्यक्रमस्य प्रथमसंस्करणस्य उद्घाटनं कुर्यात्। अत्र कार्यक्रमे भूटान देशस्य प्रधानमन्त्री दाशो शेरिंग तोब्गे इत्येषः मुख्यातिथित्वेन उद्बोधनं प्रकाशयेत्। तावत् एतस्मिन् कार्यक्रमे सहभागार्थं भूटान देशस्य प्रधानमन्त्री पूर्वमेव दिल्लीं प्राप्तवान् अस्ति। विदेशमन्त्री डॉक्टर एस जयशंकरः सबलम् उक्तवान् यत् कठिन वैश्विक भू राजनीतिक स्थित्यां G20 समूहदेशानां दृष्टिकोणानुगुणं सामञ्जस्य स्थापनम् आवश्यकम् अस्ति। असौ दक्षिणाफ्रीकादेशस्य जोहान्सबर्ग इत्यत्र G20 देशानां विदेशमन्त्रिणाम् उपवेशने सम्बोधयन् आसीत्। यूक्रेन संघर्षे असौ उक्तवान् यत् भारतं सर्वदैव वार्तायाः कूटनीतेः च पक्षे अस्ति। दक्षिणाफ्रीकादेशस्य जोहान्सबर्ग नगरे G20 समूहस्य विदेशमन्त्रिणां मन्त्रणावधौ विदेशमन्त्री डॉक्टर एस जयशंकरः सिंगापुरदेशस्य विदेशमन्त्रिणं विवियन बालाकृष्णन् इत्यमुम् अपि मिलितवान्। अत्रान्तरे नेतृद्वयेन वैश्विकस्थितिः, द्विपक्षीयसम्बन्धानां समेधनं च उद्दिश्य चर्चा कृता। तत्रैव विदेशमन्त्री डॉक्टर एस जयशंकरः तत्र जोहान्सबर्ग नगरे एव रूस देशस्य विदेशमन्त्रिणं सर्गेई लाव्रोव इत्यमुम् अपि मिलितवान्। अत्रान्तरे नेतृद्वयेन भारत-रूस द्विपक्षीयसहयोगस्य निरन्तरप्रगतेः समीक्षा कृता। एस जयशंकरः सविशेषं कथितवान् यत् रूस देशस्य विदेशमन्त्रिणा समं समाचरिते मेलनावधौ यूक्रेन संघर्षसम्बद्धे घटनाक्रमे अपि विस्तृतचर्चा सञ्जाता। अग्रे भारतीय सीमसुरक्षाबलं बांग्लादेशीयं सीमसुरक्षाबलं च अन्तरा 55तमं महिला निदेशकस्तरीयं सम्मेलनं सीमसुरक्षाबलस्य मुख्यालये सम्पन्नम्। बांग्लादेशीयः सीमसुरक्षाबलीयो महानिदेशकः मेजर जनरल मोहम्मद अशरफ जम्मा सिद्दीकी इत्यसौ उपवेशने भारत-बांग्लादेश-सम्बन्धविषये संसूचयन् खुशियारा नद्याः जलविषये चर्चा सम्पन्ना। सामान्यवार्तामाध्यमेन प्रकरणमिदं सम्पन्नतां यास्यति। The water sharing in so many rivers we have in common. So we discussed about Kushiara River mostly, and we also highlighted the sudden release of water in Tista was little more in last couple of days. So in broad we discussed in general, so that any prior release of water is notified to Bangladesh, so that without flood people can take care of their situation. That's what we highlighted. But this sharing in details, I think that's the more of the proper agenda for the River Commission and then other departments, and that's why it was beyond the mandate of this meeting. अपरतः भारतीय पक्षतः सीमसुरक्षाबलस्य महानिदेशकः दलजीत सिंह चौधरी इत्येषः अवोचत् यत् 50 गज परिमितस्थाने विवादः अस्ति, यस्मिन् उभौ देशौ चर्चारतौ। आगामिकाले कापि समस्या नैव स्थास्यति इति। 4 दिन के डिस्कशन में जो 150 गज में फेंसिंग को लेकर मसला था, क्या सोल्व हो गया है और घुसपैठ के लिए आगे क्या? काफ़ी हद तक चर्चाएं हो गई हैं और हमें पूरी उम्मीद है कि जिस प्रकार से चर्चाएं हुई हैं और जिस प्रकार से एक एक चीज़ को डिस्कस किया गया, आने वाले वक्त में कोई भी ऐसा इशू पेंडिंग नहीं रहेगा।
गतदिने राष्ट्रियजनतान्त्रिकसंयुतेः मुख्यमन्त्रिणाम् उपवेशनं दिल्ल्यां सम्पन्नतां गतम्। प्रधानमन्त्री नरेन्द्रमोदी इत्येतस्य उपवेशनस्य असौ अध्यक्षतां कृतवान्। उपवेशने एतस्मिन् आन्ध्रप्रदेशस्य मुख्यमन्त्री चन्द्रबाबू नायडुः, भाजपादलीयः अध्यक्षः जगत्प्रकाश नड्डाः, गृहमन्त्री अमितशाहः, जदयूदलीयः अध्यक्षः सञ्जय झाः, तद्दलीयो दलनसिंहः, एनसीपी अध्यक्षः अजित पवारः, राजस्थान, महाराष्ट्र, छत्तीसगढ़, हरियाणा राज्यानां मुख्यमन्त्रिणः तत्र एतस्मिन् उपवेशने उपस्थिताः आसन्। इदानीं महाकुम्भसम्बद्धा वार्ता। तीर्थराजे प्रयागे महाकुंभ तत्र पर्व आयोज्यमानमस्ति। एतस्मिन् तत्र पर्वणि अनेके जनाः श्रद्धालवः तत्र प्रतिदिनं पुण्यावगाहनं कुर्वन्तः सन्ति। एषा संख्या महती जायमाना अस्ति। साम्प्रतं क्रीडावार्ता। चैम्पियन्स ट्रॉफी इति क्रिकेट क्रीडायाः विश्वचषकस्पर्धामालिकायां भारतं स्वीयाभियानं विजयेन सह समारब्धवत्। भारतं स्वीये प्रथमे द्वन्द्वे बांग्लादेशदलं पराजयत्। प्रथमे पर्याये बांग्लादेशदलं 29,200 धावनाङ्कान् समर्जयत्। बांग्लादेशपक्षतः तौहीद हृदयः धावनाङ्कानां शतकं समार्जयत्। प्रत्युत्तरे भारतं 6 क्रीडकानां सुरक्षापूर्वकं लक्ष्यमिदं प्राप्तवत्। तत्रैव शुभमन गिल इत्यसौ धावनाङ्कानां शतकम् अधिगतवान्। अवधेयास्पदं वर्तते यत् भारतीय तीव्र कन्दुकक्षेपक्रीडकः 5 क्रीडकान् क्रीडतः बहिष्कृतवान्। असौ स्वीये क्रिकेट ऐतिह्ये अतिशीघ्रं 200 क्रीडकान् क्रीडातो बहिष्करणपूर्वकं वैश्विकं कीर्तिमानम् अर्जितवान्। भारतीयदलनायकः रोहित शर्मा अपि 11,000 धावनाङ्कान् समपूरयत्। भारतं स्वीये अग्रिमे द्वन्द्वे अस्य मासस्य 23 दिनाङ्के पाकिस्तानदलं सम्मुखीकरिष्यति। तत्रैव भारतीयदलनायकः रोहित शर्मा अपि 11,000 धावनाङ्कान् समपूरयत्। भारतं स्वीये अग्रिमे द्वन्द्वे अस्य मासस्य 23 दिनाङ्के पाकिस्तानदलं सम्मुखीकरिष्यति इत्यवधेयम्। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।